वेतालकथा अविवेकिता राज्ञः उत शिल्पिनः। दृढवती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोपितवान्। ततः वृक्षात् अवतीर्य यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, लक्ष्यस्य साधनार्थं भवान् एतस्मिन् घोरे श्मशाने प्राणान् अपि पणीकृत्य महान्तं परिश्रमं कुर्वन् अस्ति। सफलता नाप्राप्ता चेदपि अद्यावधि भवता अल्पा अपि निराशा नाप्राप्ता। अतः भवतः सङ्कल्पदृढता, साहसप्रवृत्तिः, धैर्यं च निश्चयेन श्लाघ्यानि एव। किन्तु भवतः विषये कश्चन सन्देहः अपि बाधते माम्। आत्मनि स्थितायाः बुद्धिमत्तायाः प्रेरणया भवान् कार्यं करोति उत मूर्खतायाः प्रेरणया इति मया न अवगतम्। अहं बुद्धिमत्तया प्रेरितः अस्मि इति चिन्तयन् भवान् मूर्खतया प्रेरितः अपि स्यात्। कदाचित् कलाकारः विरागशर्मा इव। सः विरागशर्मा मूर्खतया प्रेरितः आसीत् इत्यतः महान्तं प्रयत्नं कृत्वा अपि अन्ते फलप्राप्तिसमये प्रयत्नात् विमुखः जातः। भवतः मार्गायासपरिहारार्थं तस्य कथां विस्तरेण श्रावयामि। श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं चक्रवाकराज्यं शशिधरवर्मा नाम राजा पालयति स्म। तस्य एकमात्रा पुत्री चम्पकमाला अनुपमसुन्दरी सा। राजपरिवारस्य महिलाः असूर्यं पश्याः आसन्। अतः चक्रवाकराज्यस्य जनाः न जानन्ति स्म यत् चम्पकमालायाः सौन्दर्यं कीदृशम् इति। कदाचित् चम्पकमाला पितरं निवेदितवती यत् अहं मम प्रतिमां द्रष्टुम् इच्छामि इति। पुत्र्याः इच्छायाः पूरणार्थं राजा राज्यस्य सर्वान् शिल्पिनः निमन्त्रितवान्। कल्पनाबलेन एव राजकुमार्याः प्रतिमा निर्मातव्या आसीत्, यतः राजकुमारीं द्रष्टुं कस्यापि अनुमतिः न आसीत्। एवं स्थिते अपि बहवः कलाकाराः राजधानीम् आगत्य कल्पनाबलेन सुन्दरीः प्रतिमाः निर्मितवन्तः। किन्तु तासु कापि राजकुमार्याः सौन्दर्यं न प्रतिबिम्बति स्म। अतः खिन्नः राजा पुनः उद्घोषितवान्, यः शिल्पी राजकुमार्याः अपूर्वप्रतिमां निर्माति सः प्रधानशिल्पिस्थाने प्रतिष्ठापयिष्यते इति। तरुणशिल्पी विरागशर्मा एतां घोषणां श्रुतवान्। सः वज्रकूटे शिल्पशास्त्रस्य अध्ययनं समाप्य वृत्तिक्षेत्रस्य प्रवेशार्थं मार्गं चिन्तयन् आसीत्। तदीयः पिता प्रकम्पनशर्मा अपि श्रेष्ठः शिल्पी एव। वार्धक्यकारणतः सः शिल्पकार्यं स्थगितवान् आसीत्। गृहम् आगतः विश्वशर्मा पितरं पृष्टवान्, सकृत् अपि अदृष्टायाः राजकुमार्याः प्रतिमायाः निर्माणं किं केनचित् वा कर्तुं शक्यम् इति। एतत् श्रुत्वा पिता प्रकम्पनशर्मा मन्दहासपूर्वकम् अवदत्, भवतः एषः प्रश्नः सहजः। अन्ये अपि शिल्पिनः एतं प्रश्नं पृच्छन्तः सन्ति। सकृत् अपि अदृष्टायाः अपि राजकुमार्याः प्रतिमायाः निर्माणं कष्टसाध्यं स्यात्, न तु असाध्यम्। योगशक्त्या मन्त्रतन्त्रादिकबलेन वा मनसः एकाग्रतां सम्पाद्य निर्मातुम् इष्टस्य शिल्पस्य स्वरूपम् अन्तश्चक्षुणा द्रष्टुं शक्यम्।
प्राचीनाः बहवः शिल्पिनः एतादृशं सामर्थ्यं प्राप्तवन्तः आसन्। अतः एव ते मन्दिरादिषु देवदेवतादीनाम् अपूर्वप्रतिमाः निर्मातुं शक्तवन्तः इति। योगशक्तिं विना किम् एतत् कार्यं सर्वथा असाध्यम्? इति मध्ये अपृच्छत् विरागशर्मा। असाध्यं किं वा अस्ति लोके? अलौकिकशक्तीनां साहाय्येन अपि तादृशं सामर्थ्यं प्राप्तुं शक्यम्। अस्माकं राज्यस्य आग्नेयदिशि अरण्यप्रदेशे प्रत्यमावास्यं यक्षाः सम्मिलन्ति। देवगणीयाः ते मन्त्रतन्त्रकोविदाः असाध्यसाधकाः च भवन्ति। तेषां साहाय्यं प्राप्तं चेत् अदृष्टायाः अपि राजकुमार्याः प्रतिमा अवश्यं निर्मातुं शक्या इति अवदत् प्रकम्पनशर्मा। एवं तर्हि किम् अहं यक्षाणां साहाय्येन राजकुमार्याः प्रतिमां निर्मातुं शक्नुयाम्? इति अपृच्छत् विरागशर्मा। कुतो न? साहसं करणीयं जीवने। साहसे श्रीः प्रतिवसति। प्रधानशिल्पित्वं प्राप्तव्यम् इति ममापि इच्छा आसीत्, किन्तु सा सफला न जाता। यदि भवान् यक्षाणां साहाय्येन राजकुमारी प्रतिमां निर्माय प्रधानशिल्पिपदे प्रतिष्ठितः भवेत्, तर्हि महान् आनन्दः स्यात् मम। यक्षाणां साहाय्येन बहवः स्वमहत्वाकाङ्क्षां पूरयितुं शक्तवन्तः इति कथा श्रूयते। अतः भवान् अपि प्रयत्नं करोतु नाम, इति वदन् पुत्रं प्रोत्साहितवान् प्रकम्पनशर्मा। पितुः आशीर्वादं प्राप्य अनन्तरदिने एव विरागशर्मा अरण्यं प्रति प्रस्थितवान्। अमावास्यादिने सूर्यास्तसमये सः यक्षभूमिं प्राप्तवान्। सः सरोवरस्य कस्यचित् तीरे वृक्षस्य अधः उपविश्य गृहात् आनीताः रोटिकाः खादित्वा सरोवरजलं पीत्वा विश्रान्त्यर्थं सुखेन उपविष्टवान्। श्रान्तिकारणतः तस्य नेत्रे निमीलिते जाते। अल्पे एव काले सौन्दर्यौकयोश्चित् हासध्वनितः तस्य निद्रा भग्ना। तयोः आकारस्य, वेशभूषणस्य, आभरणादीनां च दर्शनात् विरागशर्मा अवगतवान् यत् एते यक्षकुले जाते एव इति। कथं वार्तालापस्य आरम्भः करणीयः इति यावत् सः चिन्तयन् आसीत्, तावता तयोः अन्यतरा यक्षकन्या अपृच्छत्, अये मानवयुवक, एतस्मिन् रात्रिकाले घोरारण्ये कथम् उपस्थितः भवान्? अत्र किं कार्यं भवतः? इति। विरागशर्मा ते विनयेन प्रणम्य स्वस्य आगमनस्य उद्देशं निवेद्य तयोः साहाय्यं प्रार्थितवान्। ते परस्परं समालोचनं कृतवत्यौ। ततः एका उक्तवती, सकृदपि दर्शनं विना कस्याश्चित् व्यक्तेः प्रतिमायाः निर्माणं सर्वथा असम्भवम्। असम्भवम् अपि तत् कार्यम् आवां सम्भवं कर्तुं शक्नुवः। आवाभ्याम् उच्यमानं कृतं चेदेव आवां तत् करिष्यावः। मम नाम चपला इति। मम सख्याः नाम चञ्चला इति। यदि भवान् आवयोः प्रतिमायाः निर्माणम् अङ्गीकुर्यात्, तर्हि राजकुमारीम् आवाम् अत्र एव आनीय दर्शयिष्यावः इति। विरागशर्मा तयोः यक्षकन्ययोः नियमम् अङ्गीकृतवान्। ततः चपला किमपि मन्त्रं जपन्ती चञ्चलां स्पृष्ट्वा उक्तवती, भवता द्रष्टुम् इष्टा राजकुमारी चम्पकमाला एषा एव। एतां दृष्ट्वा प्रतिमां निर्मातुम् अर्हति भवान् इति। अनन्तरक्षणे एव राजकुमारी चम्पकमाला तस्य पुरतः स्थितवती। तां दृष्ट्वा विश्वशर्मा आश्चर्यचकितः। चञ्चला कुत्र गता? इति आश्चर्येण पृष्टवान् विरागशर्मा। अहम् एव चञ्चला।
मया राजकुमार्याः रूपमात्रं धृतम्। किं मम कण्ठस्वरः न अभिज्ञायते? इति पृष्टवती राजकुमारी रूपेण स्थिता चञ्चला। अहो आश्चर्यम्! यक्षकन्यकाः भवत्यः असाध्यम् अपि साध्यं कर्तुं समर्थाः। किन्तु प्रतिमा निर्मातव्या चेत् श्रेष्ठा शिला खलु आवश्यकी। प्रकाशः अपि आवश्यकः। प्रकाशस्य अभावे कथं वा शिल्पनिर्माणम्? इति उक्तवान् विश्वशर्मा। चपला पुनरपि मन्त्रोच्चारं कृतवती। अनन्तरक्षणे एव शिल्पार्थम् अपेक्षिता शिला प्रत्यक्षा जाता। राजकुमारीरूपस्य उपरि कौमुदीप्रकाशः पतितः। विरागशर्मा आत्मना सह आनीतानां टङ्कादीनां साहाय्येन शिल्पनिर्माणम् आरब्धवान्। तस्य कार्यस्य मन्दप्रगतिं दृष्ट्वा चञ्चला उक्तवती, भवतः कार्यस्य वेगः अत्यल्पः। यदि एतेन एव वेगेन कार्यं क्रियेत तर्हि मासात्मके अपि काले भवतः कार्यं समाप्तं न भवेत्। अतः भवतः टङ्कादिसाधनेषु शतगुणितां शक्तिं पूरयामि। शीघ्रातिशीघ्रं कार्यं समापयतु इति। विरागशर्मा तल्लीनतया कार्यं कुर्वन् घण्टाभ्यन्तरे राजकुमार्याः प्रतिमां सज्जीकृतवान्। ततः यक्षकन्ययोः कृते कृतज्ञतां समर्पयन् सः उक्तवान्, भवत्योः कृपया असाध्यम् अपि कार्यं साध्यं जातम्। तदर्थं कोटिशः कृतज्ञतां समर्पयामि। यदि भवत्यौ एतां प्रतिमां मम गृहं प्रापयतः तर्हि अग्रिमायाम् अमावास्यायाम् आगत्य भवत्योः प्रतिमे निर्मास्यामि इति। नेत्रनिमीलनं करोतु। अचिरात् एव भवतः इष्टं सिद्धं भविष्यति इति उक्तवत्यौ ते कन्यके। नेत्रनिमीलानन्तरं क्षणाभ्यन्तरे एव सः प्रतिमासहिततया स्वगृहस्य अङ्गणे उपस्थितः जातः। यदा सूर्योदयः जातः तदा सूर्यकिरणाः प्रतिमायाः उपरि पतिताः। तदा तु प्रतिमा अत्यपूर्वतया अशोभत। विश्वशर्मा प्रवृत्तं समग्रं पितरं निवेद्य अवदत्, तात, भवतः आशीर्वादेन प्रोत्साहनेन च एतत् कार्यं सिद्धम् इति। सः तस्मिन् एव दिने राज्ये सन्देशं प्रेषितवान्। राजकुमार्याः प्रतिमा सिद्धा अस्ति। राजभवनं प्रति तां नेतुं व्यवस्था करणीया इति। राजा प्रतिमां राजभवनं प्रति आनायितवान्। प्रतिमायाः सौन्दर्यम् उत्कृष्टतां च दृष्ट्वा राजा आश्चर्यचकितः। राजकुमारी चम्पकमाला प्रतिमां दृष्ट्वा उक्तवती, अहो, अपूर्वः शिल्पः! मम प्रतिबिम्बम् इव अस्ति। एतादृशी अपूर्वसृष्टिः न दृष्टपूर्वा न वा श्रुतपूर्वा इति। राजा शशिधरवर्मा राजसभाम् आयोज्य पूर्णायां सभायां विरागशर्मणः शिल्पकलाकौशल्यस्य प्रशंसां कृत्वा तम् उद्दिश्य अवदत्, भवत्सदृशः शिल्पी प्रपञ्चे अन्यः नास्यात् इति भाति मम। मम भागिनेयी मञ्जुला तु भवन्तं विश्वकर्माणम् उक्तवती। तस्याः काचित् इच्छा अस्ति यत् एतादृशी एव मदीया प्रतिमा अपि निर्मापणीया इति। अतः तस्याः प्रतिमायाः निर्माणं करोतु कृपया इति प्रार्थना मम। तन्निर्माणसमाप्तेः अनन्तरसप्ताहे एव भवन्तं प्रधानशिल्पिस्थाने नियोजयिष्यामि इति। राज्ञः वचनं श्रुत्वा विश्वशर्मा म्लानमुखः क्षीणोत्साहश्च जातः। सः क्षणकालं विचिन्त्यम् अवदत्, प्रभो, अहं गृहं गत्वा किञ्चित् विचिन्त्य मम निर्णयं कथयिष्यामि। तदर्थं दिनद्वयात्मकः कालः अपेक्षितः। इदानीं गमनार्थम् अनुज्ञा दातव्या इति।
राज्ञः अनुज्ञां प्राप्य राजधानीतः निर्गतः विश्वशर्मा गृहं प्राप्य पितरम् अवदत्, श्वः प्रातःकाले एव आवां वज्रकूटस्थं गुरोः गुरुकुलं गच्छाव। तत्रैव स्थित्वा यथाशक्ति कलासेवां करवाव। सः प्रदेशः एतस्मात् राज्यात् बहिः अस्ति। तत्रैव गृहं निर्माय निश्चिन्ततया जीवनं यापयाव। तस्य प्रदेशस्य राजा शशिधरवर्मतः अपि अधिकज्ञानी समर्थः च। यद्यपि तेन विशेषप्रोत्साहः नादीयेत, तथापि शशिधरवर्मा इव पीडां तु न दद्यात् इति। वेतालः एवं कथां समाप्य अवदत्, राजन्, विरागशर्मा बुद्धिमान्, ज्ञानी, साहसी च स्यात् नाम, तथापि तस्मिन् अविवेकिता अपि अस्ति इति तु अङ्गीकरणीयम् एव। राज्यस्य प्रधानशिल्पिस्थानं प्राप्तव्यम् इति स्वप्नं पश्यन् आसीत् सः। तदर्थम् एव तेन महान् परिश्रमः अनुष्ठितः अपि। किन्तु प्रधानशिल्पित्वप्राप्तिक्षणः यदा सन्निहितः, तदा सः स्वमतिं परिवर्तितवान्। किम् एतत् विवेकिनः लक्षणम्? यक्षकन्ययोः साहाय्येन यथा चम्पकमालायाः प्रतिमा निर्मिता, तथैव मञ्जुलायाः प्रतिमायाः निर्माणम् अपि कर्तुं शक्यमासीत्। अल्पः श्रमः पुनः कृतः चेत् गौरवं सम्पत्तिः च प्राप्तुं शक्यमासीत्। एवं स्थिते अपि सः तं स्थानप्राप्तिविचारं परिवर्तितवान् किमर्थम्? राज्यत्यागविचारः किमर्थं कृतः तेन? ज्ञानित्वम् अविवेकित्वं च तस्मिन् अस्ति इत्येतस्य किं प्रमाणान्तरम् अपेक्ष्यते? किं भवान् विरागशर्मणः ज्ञानित्वं प्रतिपादयितुम् इच्छति? मम एतेषां प्रश्नानाम् उत्तरं जानन् अपि यदि भवान् न वदेत्, तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनेन स्थातुम् अशक्तः त्रिविक्रमः अवदत्, वस्तुतः राजकुमारीम् अदृष्ट्वा तस्याः प्रतिमा निर्मातव्या इति शशिधरवर्मा घोषितवान् यत् तदेव सर्वथा अनुचितम्। असम्भवे कार्ये शिल्पिनां योजनं विवेकिनः लक्षणं न। तथापि विरागशर्मा पितुः मार्गदर्शनं प्राप्य यक्षकन्ययोः साहाय्यं प्राप्नुवन् असम्भवं सम्भवीकृतवान्। किन्तु राजा विरागशर्मणः प्रयत्नस्य पृष्ठभूमिकाम् अवगन्तुं प्रयत्नम् एव न कृतवान्। एतत् एव तस्य मूर्खतां द्योतयति। प्रधानशिल्पिस्थाने विरागशर्मणः नियुक्तः पूर्वम् एव सः आज्ञापितवान् यत् मञ्जुलायाः प्रतिमा निर्मातव्या इति। एतत् श्रुत्वा विरागशर्मा चिन्तितवान्, इदानीम् एव एवं चेत् प्रधानशिल्पित्वप्राप्तेः अनन्तरं न ज्ञायते एतादृशानि कार्याणि कतिवारं करणीयानि भवेयुः इति। यक्षकन्यकयोः साहाय्यं पुनः पुनः प्राप्तुं प्रयत्नः अनुचितः। न प्राप्येत अपि तत् पौनःपुन्येन। मूर्खस्य अल्पज्ञस्य एतादृशस्य राज्ञः सेवातः अपि गुरुकुले स्थित्वा क्रियमाणा कलासेवा एव श्रेष्ठा इति। अतः एव सः शशिधरवर्मणः राज्यम् एव परित्यक्तवान्। यदि तदीये राज्ये स्थीयेत, तर्हि कदाचित् वा राजादेशबन्धः पीडायै भवेत् एव। अतः तेन विवेकपूर्णनिर्णयः कृतः। वस्तुतः अविवेकिता अस्ति न विश्वशर्मणि, अपि तु शशिधरवर्मणि इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथा पूर्वं वृक्षस्य शाखाम् अवलम्बितवान्।